माता अर्थं जानन्ति आं न आम् आम् अस्तु जननी आम् माता माता जननी भेदः कः नास्ति नास्ति वा अस्तु तदेव संस्कृत नास्ति चेत् किमर्थं पदद्वयं तदेव संस्कृतस्य वैशिष्ट्यमस्ति या जन्मं ददाति सा जननी यः जन्मं ददाति सः जनकः तर्हि अस्माकं सर्वेषां कृते जननी एका एव जनकः एकः एव परन्तु मातापिता यः कोऽपि भवितुम् अर्हति अस्माकं रक्षणं यः करोति मम माता अस्ति पिता अस्ति अस्माकं जन्मं यः ददाति या ददाति जनकः जननी मोस्ट ऑफ अस इट इज द सेम पर्सन परन्तु आवश्यकता नास्ति अस्माकं बाल्यकालतः वर्धनपर्यन्तं कति जनाः अस्माकं रक्षणं कृतवन्तः पोषणं कृतवन्तः ज्ञानं दत्तवन्तः मातापिता स्थाने उपविश्य दत्तवन्तः कथं पश्यति संस्कृतस्य वैशिष्ट्यं माता पिता जनकः जननी अस्तु